काव्यस्य ज्ञानं कवेः सहृदयस्य च कृते आवश्यकं वर्तते। कीदृशस्य काव्यस्य किमर्थं ज्ञानम् आवश्यकं वर्तते? तर्हि अत्र कथ्यते कीर्ति परमाह्लाद गुरुराज देवता प्रसादाद्यनेक प्रयोजनकस्य। तो कीर्तिश्च कीर्तिः वर्तते यशः परमाह्लादः। अत्र परम शब्दः लोकोत्तरस्य बोधकः। लोकात् उत्कृष्टः लोकोत्तरः यः आह्लादः वर्तते। अतएव परमाह्लाद इति पदस्य व्याख्यानं मर्म प्रकाशे कृतं वर्तते। परमाह्लादः विगलित वेद्यान्तरानन्दः। अयम् एतादृशः आनन्दः यस्मिन् वेद्यान्तरम् अन्यत् वेद्यं वस्तु अन्यः वेद्यः पदार्थः विगलितः भवति। यदा काव्यजन्यः आनन्दः समुद्भवति तदा तत्र रत्यादि भावानां ये विभावाः सन्ति, अनुभावाः व्यभिचारिणः सन्ति, तेषां तु स्थितिः भवत्येव, किन्तु तद्भिन्नं यत् घटपटादि वर्तते वेद्यान्तरं तत्र विगलितं भवति। तो विगलित वेद्यान्तरानन्दः आनन्दः त्रिधा भवति। लौकिक वस्तु प्राप्तिजन्यः आनन्दः एवं काव्यजन्यः आनन्दः। अन्ते परमानन्दः वर्तते ब्रह्मानन्दः, यत्र किमपि वेद्यं न भवति, वेद्योपराग रहितं भवति। किन्तु काव्यजन्ये आनन्दे रसानुगुणानां विभावादीनां प्रतीति भवति। अतः विगलित वेद्यान्तरः आनन्दः इति उक्तम्। एतद् विषये विशेष रूपेण रस निरूपण प्रसंगे प्रतिपादयिष्यते। तत् परमाह्लादः लोकात् उत्तरः उत्कृष्टः एवं च ब्रह्मानन्दात् अवरः आह्लादः। गुरवश्च राजानश्च देवताश्च। गुरुराज देवताः काव्येन गुरवः राजानः देवताश्च प्रसादयितुं शक्यन्ते। गुरौ प्रसन्ने सति भोगः मोक्षश्च करस्थ एव भवति। राजनी प्रशासके प्रसन्ने अर्थलाभः भवति। देवतायां प्रसन्नायाम् अपि यथेष्टलाभः। यथा मयूरभट्टस्य कुष्ठरोगात् निवृत्तिः जाता तत्कीर्तिश्च परमाह्लादश्च गुरुराजदेवतानां प्रसादः प्रसन्नतात् गुरुराजदेवता प्रसादश्च आदयः येषां तानि कीर्ति परमाह्लाद गुरुराजदेवता प्रसादादीनि यानि अनेकानि प्रयोजनानि सन्ति। अनेकानि प्रयोजनानि सन्ति यस्य तस्य तादृश प्रयोजनकस्य। वैकल्पिकः समासान्तः कप प्रत्ययः बहुव्रीहि समासं सूचयति। काव्यस्य प्रयोजनानि सन्ति आदिना अनेकानि कान्तासंहितोपदेशादीनि ग्राह्यानि। तो यस्मात् कारणात् काव्यं सप्रयोजनम्। अतः काव्यस्य व्युत्पत्तिः अनिवार्या वर्तते, न सर्वस्य कृते कवेः सहृदयस्य च कृते। कविसहृदयोः काव्यस्य व्युत्पत्तिः अनिवार्या वर्तते। तस्मात् यदि काव्यं विमर्शते तर्हि काव्यस्य लक्षणं सर्वप्रथमं निरूप्यते। पुनः प्रश्नः यदि काव्यं ज्ञापनीयं निरूपणीयं तर्हि तस्य निरूपणस्य एषायपि रीतिः भवितुम् अर्हति। गुणालङ्कारादयः धर्माः निरूपणीयाः। एवं निरूपितेषु गुणालङ्कारादिषु धर्मेषु इदं वक्तव्यं गुणालङ्कारादिमत्
काव्यम उच्यते यस्मिन् गुणालंकारादयः भवन्ति रसादयः भवन्ति गुणालंकार रसरीति वक्रोक्ति प्रभृतयः भवन्ति ध्वनि प्रभृतयः भवन्ति तत्काव्यम। तो काव्यम गुणालंकारादिभिः अपि निरूपणीयं भवितुम् अर्हति। तर्हि पूर्वं गुणादीनामेव निरूपणं कर्तव्यं। गुणादि निरूपणद्वारा काव्यं बोधनीयम् इति प्रथमः पक्षः समुदेति। तदेव उच्यते गुणालंकारादिभिः निरूपणीये तस्मिन् काव्ये। गुणालंकारादिभिः काव्यं निरूपणीयं वर्तते। गुणालंकारादिभिः इति यत् पदं वर्तते तत्र तृतीया विभक्ति अस्ति। अत्र तृतीयायाः अर्थः प्रकारता प्रकारः वा वर्तते इति नागेशभट्टस्य व्याख्यानेन ज्ञायते। नागेशभट्टः लिखति गुणेति विशेषणैरित्यर्थः। गुणालंकारादिभिः विशेषणैः काव्यस्य निरूपणं कर्तव्यं कि एते गुणालंकारादयः सन्ति एतानि विशेषणानि यत्र भवन्ति तत् काव्यम उच्यते। तो गुणालंकारादिभिः निरूपणीये तस्मिन् इत्यनेन तत्शब्देन काव्ये काव्यं ग्राह्यं। पूर्वं हि काव्यस्य इति पदं प्रयुक्तं तस्य एव परामर्शः अत्र अस्ति। काव्यं वर्तते निरूपणीयं। पूर्वमेव उक्तं निरूपयतेः अर्थः वर्तते बोधानुकूलः शब्दप्रयोगः। तर्हि एवं अग्रे वर्तते अनीयर प्रत्ययः। तो अनीयर प्रत्ययस्य अत्र अर्थः आश्रयता विषयता कर्मता इति वर्तते। तो निरूपणस्य यः विषयः भवति काव्यं निरूपणस्य विषयः। वस्तुतः काव्ये निरूपणस्य विषयता अर्थात विशेष्यता रूपा विषयता साक्षात् नास्ति। निरूपणेन बोधः जन्यते तस्य बोधस्य विषयः काव्यं भवति। तर्हि बोध विशेष्यता काव्ये भवति। एवं काव्यस्य निरूपण विषयता निरूपण विशेष्यता बोधद्वारा भवति ज्ञानद्वारा भवति स्वतः न। ज्ञानस्य विशेष्यः भवति काव्यं। यथा एवं उच्यते यदा कि गुणालंकारादिमत् काव्यम्। अत्र यत् तस्य ज्ञानस्य प्रकारता गुणालंकारादिषु अस्ति। काव्यपदार्थे विशेष्यता वर्तते। गुणालंकारादियुक्तं काव्यं भवति इति ज्ञाने काव्यं विशेष्यं विषयता वर्तते काव्ये। तन्निरूपणेन शब्दप्रयोगेन जन्यः यः वर्तते बोधः अर्थात् जन्यं यत् वर्तते ज्ञानं तस्य ज्ञानस्य विशेष्यता काव्ये भवति न तु साक्षात् विशेष्यता काव्ये भवति। रसचंद्रिकाकारेण काव्ये निरूपण विशेष्यता याचित मंडन्येन प्रतिपादिता अस्ति। कश्चित् पुरुषः या काचित् स्त्री तथा भवति यत् तस्याः तस्य वा समीपे धनं न भवति अतः मंडनम् अलंकारः न भवति। तो यदि कस्यचित् दरिद्रस्य स्त्री विवाहादौ उत्सवे अन्य गृहं जिगमिषति तदा एषा परंपरा आसीत् वर्तते च कि या प्रतिवेशिनी भवति अथवा स्वगृहे एव अन्या काचित् भवति तस्याः आभूषणेन आत्मानम् अलंकरोति। तो याचितं यत् वर्तते मंडनम् अलंकारः तेन भूषितत्वं तस्यां भवति। तथैव निरूपणस्य विशेष्यता या वर्तते
सा काव्यता विशेष्यता या वर्तते सा तु वस्तुतः निरूपणजन्य ज्ञानस्य विशेष्यता वर्तते। तो ज्ञानात् सा विशेष्यता निरूपणेन याचिता। एवं अत्र अनेके विचारा सन्ति, तत् अत्र न प्रतिपाद्यन्ते, सुकुमारमतीनाम् उद्वेगः न भवेत् इति। अस्तु, तो गुणालंकारादिभिः प्रकारैः निरूपणीये निरूपणस्य विशेष्ये बोधद्वारा विशेष्ये तस्मिन् इत्यर्थः। अथवा निरूपण पदार्थः एव विशिष्टः यदि स्वीक्रियते, बोधानुकूल शब्द प्रयोगः स्वीकृतः एव वर्तते, तर्हि याचित मंडन न्यायस्य प्रवृत्तिः यत्र न अस्ति। तो निरूपणस्य विशेष्ये काव्ये, तो काव्ये गुणालंकारादि निष्ठ प्रकारता निरूपिता विशेष्यता भवति, निरूपण विशेष्यता भवति। तो गुणालंकार आदिभिः प्रकारैः निरूपणीये निरूपणस्य विषये तस्मिन् काव्ये इत्यर्थः जातः। गुणालंकारादिभिः इत्यत्र तृतीया विशेषण रूपे अर्थे नास्ति, अपितु गुणालंकारादयः काव्यस्य उपलक्षणानि सन्ति। अतः इत्थं भूतलक्षणे इति सूत्रेण उपलक्षणार्थे तृतीया यत्र स्वीकरणीया। उपलक्षणं भिन्नं भवति, विशेषणं भिन्नं भवति। लक्ष्ये सर्वदा वर्तमानं सत् यत् व्यावर्तकं भवति तत् लक्षणं भवति, तत् विशेषणं भवति। यथा उच्यते श्वेतः अश्वः, त अत्र श्वेत गुणः अश्वे सदा विद्यमानः सन् अश्वं सजातीयेभ्यः कृष्णास्वादिभ्यः व्यावर्तयति, पृथक् करोति। तो विशेषणं सधर्मः वर्तते, यह विशेष्ये विद्यमानं भवति, विद्यमानं सत् व्यावर्तकं भवति। किन्तु उपलक्षणं वर्तते अविद्यमानं सद्व्यावर्तकम्। यत् उपलक्षणीये बोधनीये व्यावर्तनीये अर्थे अविद्यमानं भवति। अविद्यमानम् इत्यत्र नय ईषदर्थे स्वीकरणीयः। त ईषत् विद्यमानं कञ्चित् कालं यावत् यः पदार्थः कस्मिंश्चित् तिष्ठति और तं पदार्थम् अन्येभ्यः व्यावर्तयति, तदा तत् उपलक्षणम् उच्यते। एतत् प्रसिद्धं वर्तते। कञ्चित् ग्रामं गतवान्, पृष्टवान् देवदत्तस्य गृहाः के सन्ति। तदानीं देवदत्तगृहेषु काकः उपविष्टः आसीत्। तदा ग्रामीणेन उक्तं, काकः यत्र उपविष्टः अस्ति ते एव गृहाः देवदत्तस्य सन्ति। काकवन्तः देवदत्तस्य गृहाः। काकः यावत् गृहं स्थास्यति तावत् तत्र न स्थास्यति, कञ्चित् कालं यावत् तत्र स्थितः अस्ति काकः। तो देवदत्त शब्दस्य यस्मिन् गृहे शक्तिग्रहः जातः, संकेतग्रहः, तो शक्तिग्रह काले काकः उपस्थितः आसीत्। किन्तु पश्चात् देवदत्त गृह इति कथनेन काकरहितस्यैव देवदत्त गृहस्य उपस्थिति भवति। व्यवहारेऽपि द्रष्टुं शक्यते। कश्चित् मार्गे गच्छति, कथयति देवदत्तः कः अस्ति, तर्हि केनचित् उक्तं रक्तांबरः देवदत्तः। रक्तम् अंबरं यस्य शरीरे अस्ति वस्त्रं स देवदत्तः। त रक्तांबरं यत्र देवदत्तस्य विशेषणं नास्ति, उपलक्षणं वर्तते। यस्य जटाः भवन्ति स तपस्वी उच्यते। तो जटाः तपस्वितायाः उपलक्षणानि सन्ति। अतः अविद्यमानं सद्व्यावर्तकम् उपलक्षणं भवति, विद्यमानं सद्व्यावर्तकं विशेषणं भवति। काव्ये गुणालंकारादयः ये सन्ति ते
उपलक्षण रूपाः धर्माः सन्ति। यतो हि पंडितराजेन अग्रे उक्तं वर्तते यत् गतोस्तमर्कः इति वाक्यं वर्तते। अत्र गुणाः अलङ्काराः न सन्ति, किन्तु अनेन वाक्येन प्रकरणवक्त्रादि भेदे सति अनेके चमत्कारिणः अर्थाः बोध्यन्ते। अतः रमणीयार्थबोधकत्वेन गतोस्तमर्कः इति काव्यं वर्तते। एवं उदितं मण्डलमिन्दोः इन्दोः मण्डलम् उदितम् अत्रापि गुणाः अलङ्काराश्च न सन्ति अस्मिन् वाक्ये, किन्तु नाना चमत्कारी व्यङ्ग्य व्यञ्जके अस्मिन् वाक्ये काव्यत्वम् अस्ति, किन्तु गुणादयः न सन्ति। अतः गुणालङ्कारादिभिः उपलक्षणैः उपलक्षितत्वेन निरूपणीयं भवति काव्यं। तो गुणालङ्कारादिभिः उपलक्षितत्वेन निरूपणीये काव्ये गुणाः अलङ्काराः रीतयः रसाः एते चमत्कार प्रयोजकाः। सर्वैः चमत्कारः एव जन्यते। अतः चमत्कारिणः अर्थस्य प्रतिपादकः शब्दः काव्यम् इति अग्रे प्रतिपादयिष्यते। और चमत्कार प्रयोजकाः नाना सन्ति। क्वचित् गुणः भवति, क्वचित् न भवति, क्वचित् अलङ्कारः भवति, क्वचित् न भवति। इत्थं गुणालङ्कारादिभिः इत्यत्र या तृतीया वर्तते सा नागेश मते प्रकार रूपे अर्थे वर्तते, रसचंद्रिकाकार मते उपलक्षणार्थे वर्तते। तत्र रसचंद्रिकाकार मतं युक्ति सम्मतं प्रतीयते। यतो हि मूले एव तथा उक्तं वर्तते गुणालङ्कारादीनाम् अभावस्यापि स्थले काव्यत्वं भवति। अस्तु, तर्हि काव्यं निरूपणीयं तत् गुणालङ्कारादिभिः उपलक्षितत्वेन अथवा विशिष्टत्वेन निरूपणीयं काव्यं वर्तते। निरूपणस्य विशेष्यं काव्यं वर्तते। तस्मिन् विशेष्ये तस्मिन् इत्यत्र सप्तमी वर्तते। तत्पदेन काव्यं गृहीतम्। अत्र सप्तमी विभक्ति या अस्ति तस्याः अर्थः वर्तते निष्ठत्वं विद्यमानत्वं। तत् काव्ये निष्ठा या काव्ये विद्यमाना या वर्तते विशेष्यता। अग्रे पदं वर्तते विशेष्यतावच्छेदकम्। अत्र विशेष्यता पदार्थे सप्तम्यर्थस्य अन्वयः भवति। तर्हि अर्थः भवति काव्यनिष्ठ विशेष्यतायाः अवच्छेदकं परिचायकं लक्षणं भवति। अतः लक्षणं पूर्वं निरूप्यते। यदा उच्यते कि गुणालङ्कारादिमत् काव्यं भवति इति ज्ञानं भवति यदा, तदा ज्ञान विशेष्यता काव्ये वर्तते। तत्र विशेष्यतायाः अवच्छेदकं काव्यत्वं वक्तुं शक्यते। तर्हि काव्यत्वं किम् अस्ति इति ज्ञातव्यं भवति। तर्हि काव्यस्य यदि लक्षणम् उच्यते रमणीयार्थ प्रतिपादकः शब्दः, तदा काव्यनिष्ठ विशेष्यतायाः अवच्छेदकं रमणीयार्थ प्रतिपादक शब्दत्वरूपं लक्षणं भवति। अत्र लक्षणस्य प्रयोजनम् अपि उच्यते। कस्यचित् पदार्थस्य यदि लक्षणं क्रियते तस्य किं प्रयोजनं? प्रयोजनम् अस्ति तत्तत्पदेन व्यवहारः। कि यस्मिन् द्रव्ये गन्धः भवति तत्र द्रव्यं पृथ्वी इति पदेन व्यवहर्तव्यम्। तो लक्षणस्य प्रयोजनं वर्तते व्यवहारः। एवं लक्षणस्य द्वितीयं प्रयोजनं वर्तते भेद बुद्धिः। घटः भिन्नः अस्ति पटात्। तत्र किं कारणं वर्तते? घटस्य लक्षणम् असाधारण धर्मः कश्चन व्यावर्तकः भवेत्। तर्हि लक्षणं यत् भवति तत् लक्ष्येतरस्मात् यत् भेदस्य ज्ञानं वर्तते तत्र साधनं भवति। यथा अत्र एव द्रष्टुं शक्यते कि
काव्येतरेभ्यः भिन्नम् अस्ति। काव्ये तदितरेभ्यः शास्त्रादिभ्यः भेदः साधनीयः वर्तते। काव्यं वर्तते पक्षः, अनुमाने पक्षः भवति, सपक्षः भवति, विपक्षः भवति इति तु अस्ति। तो काव्य रूपे पक्षे तदितर भेद बुद्धि साध्या वर्तते। काव्यं तदितर भिन्नम् अस्ति। तदितर भेद बुद्धि साध्यभूता तत्र साधनं किं भविष्यति? लक्षणम् एव साधनं भवति। रमणीयार्थ प्रतिपादक शब्दत्वात् काव्यं तदितरेभ्यः भिन्नं रमणीयार्थ प्रतिपादक शब्दत्वात्। यत्र रमणीयार्थ प्रतिपादक शब्दत्वं नास्ति तत्र काव्यपदस्य व्यवहारः न कर्तव्यः। यत् नैवं तन्नैवं, यत्र न रमणीयार्थ प्रतिपादक शब्दत्वं तत्र न काव्यत्वं, यथा शास्त्रांतर वाक्येषु। लक्षणस्य प्रयोजनं वर्तते तदितर भेद बुद्धि साधनम्। अतः लक्षणं पूर्वं निरूपणीयम्। किंच गुणालंकारादिभिः यद्यपि काव्यस्य निरूपणं कर्तुं शक्यते, किन्तु गुणालंकारादिषु निरूपितेषु काव्यस्य विषये किं वक्तव्यं? तर्हि किं वक्तव्यं? गुणालंकारादिमत काव्यं। तो गुणालंकारादयस्तु अत्र विशेषणानि सन्ति, एतानि विशेषणानि ज्ञातानि सन्ति, किन्तु गुणालंकाराः यस्मिन् तिष्ठन्ति स धर्मी कः वर्तते? यः धर्मी काव्यपदेन उच्यते। तो विशेष्यस्य ज्ञानं तत्र नास्ति, किन्तु काव्यपदार्थः यदि ज्ञातः भवति कि रमणीयार्थ प्रतिपादक शब्दः काव्यम् उच्यते, तर्हि गुण अर्थ शब्दबोधः भवति। गुणालंकारादिमान् रमणीयार्थ प्रतिपादक शब्दः काव्यम् उच्यते। लक्षण वाक्यम यत् भवति तत्र लक्ष्य पदम स्वरूपस्य बोधकं भवति कि रमणीयार्थ प्रतिपादक शब्द काव्यम। अस्मिन् वाक्ये काव्य शब्दस्य कश्चन अन्यः अर्थः नास्ति, अपितु लक्षण वाक्येनैव काव्य शब्दस्य संकेतग्रहः कार्यते। अतः काव्य पदार्थ ज्ञानाभावे काव्य पदार्थस्य कुत्र संकेतः, कस्मिन् धर्मिणि संकेतः, यत्र गुणालंकारादयः सन्ति इति निश्चयेन वक्तुं न शक्यते। यदा लक्षणं ज्ञातं भवति तर्हि गुणालंकारादीनां निरूपणे कृते सति एवं वक्तुं शक्यते गुणालंकारादि विशिष्टः रमणीयार्थ प्रतिपादक शब्दः काव्यम् उच्यते इति वक्तुं शक्यते। किन्तु काव्य पदार्थस्यैव ज्ञानस्य अभावे गुणालंकारादि मत काव्यं भवति। या गुणालंकारादि मत यत् भवति तो यत् तत् इति करणेन अननुगमः भवति। तो लक्षणं यत् भवति तत् काव्यनिष्ठ विशेष्यतायाः अवच्छेदकं भवति। गुणालंकारादिभिः विशेष्यत्वेन उपलक्षणीये वा निरूपणीये निरूपणस्य विशेष्ये तस्मिन् काव्ये तत् काव्यनिष्ठा या विशेष्यता वर्तते तस्याः विशेष्यतायाः अवच्छेदकं रमणीयार्थ प्रतिपादक शब्दत्वम् एव भवति। तो विशेष्यतावच्छेदकम् अपि वर्तते, काव्यनिष्ठ विशेष्यतावच्छेदकम् अपि वर्तते लक्षणम्। पुनश्च लक्षण ज्ञानं विना काव्ये इतर भेद बुद्धिः साधयितुं न शक्यते। काव्यम् अन्येभ्यः शास्त्रादिभ्यः भिन्नत्वेन ज्ञातुं न शक्यते। अतः तावत् सर्वप्रथमं तस्य लक्षणं निरूप्यते। तस्य असाधारण धर्म रूपं यत् लक्षणं वर्तते तत् शब्द प्रयोग जन्य ज्ञानस्य विषयः कार्यते। इत्थम् अत्र अवतरण वाक्ये काव्यस्य प्रयोजनानि उक्तानि। तत्र परमाह्लाद अत्र परम शब्देन लोकोत्तरः
विगलित विद्यांतरः आनंदः ग्राह्यः न तु ब्रह्मानंद रूपः। ब्रह्मानंद काव्यानंदयोः हि विशेषः वर्तते। गुरु राजदेवतादीनां प्रसादः अपि यस्य प्रयोजनम् अस्ति यस्य प्रयोजनं वर्तते तस्य विषये ज्ञातव्यं। केन ज्ञातव्यं? काव्य ज्ञानस्य अधिकारी कः वर्तते? कविः अस्ति, सहृदयश्च अस्ति। बिना काव्य ज्ञानं कस्मिंश्चिदपि पुरुषे कवित्वस्य, कविपदस्य, सहृदयपदस्य च व्यवहारः न भवितुम् अर्हति। काव्यज्ञत्वं यत् वर्तते तदेव कविपदस्य कवित्वरूपं। प्रवृत्तिनिमित्तं वर्तते सहृदय शब्दस्य प्रवृत्तिनिमित्तं वर्तते काव्यज्ञत्वं। काव्यज्ञानं तु निरूपणे न भवति। निरूपणं गुणालङ्कारादिभिः अपि सम्भवति, किन्तु लक्षणम् एव पूर्वम् उच्यते। यतो हि गुणालङ्कारादिभिः निरूपणीयं बोधनीयं यदि काव्यं भवेत् तर्हि केन वाक्येन बोध्यं भवेत्? गुणालङ्कारादिमत् काव्यं। गुणालङ्कारादयः विशेषणानि तु ज्ञातानि, किन्तु काव्यपदार्थः यः वर्तते स न ज्ञातः। विशेष्यतायाः गुणालङ्कारादि निष्ठ प्रकारता निरूपित विशेष्यता यस्मिन् पदार्थे भवति तस्याः अवच्छेदकं निश्चायकं लक्षणम् एव भवति। गुणालङ्कारादि निष्ठ प्रकारता निरूपित विशेष्यतायाः अवच्छेदकत्वेन तदितर भेद बुद्धौ साधनत्वेन च पूर्वं लक्षणम् एव निरूपणीयम् इति अवतरण वाक्यस्य अभिप्रायः वर्तते।